ॐ नमो वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः ॐ दशकम् इरुपतिना प्रह्लादचरितम् हिरण्याक्षेपो त्रिप्रवरवपुषा देव भवदा हदेशोक्रोधग्लपितधृतिरेदस्य सहज हिरण्यप्रारम्भकशिपुरमरारातिसदसि प्रदिज्ञामातेने तव किल मुररिपो विधातारं घोरं स खलु तपसि त्वा न चिरत पुरः साक्षात्कुर्वन् वरं लब्ध्वा जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरदिवं त्वामगणयन् निहन्तुं भूयस्तव पदमवाप्तस्य चरिपो बहिर्दृष्टेरन्दर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्य किल भुवनान्दे च मृगयन् भिया मत्वा स खलुजितकाशीदिव ततोऽस्य प्रह्लादस्समचनिसुतो गर्भवसतो मुनेर्वीणापाणेरधिगदभवद्भक्तिमहिमा स वैजात्यादैत्यशिशुरपि समेत्य गदस्त्वद्भक्तानां वरद परमोदाहरणता सुरारीणाभास्यं तव चरणदास्यं निजसुते सुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षिरममुं गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव ववृते अधीतेषु श्रेष्ठं किमिति परिपृष्टेथतनये भवद्भक्तिं वर्याम् अभिगतधि पर्याकुलदृधि गुरुभ्यो रोषित्वा सहजमधिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धसुबहुमधितो दिग्गजगणैर् महासर्पैर्दष्टोऽप्यनश नगराहारविदुद गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नै विभो त्वयिन्यस्तात्मत्वात् किमपि न निपीठामभजत ततः शङ्गाविष्टस्स पुनरतिदुष्टोऽस्य जनको गुरुक्त्याः किल वरुणपाशैस्तमरुण गुरोश्चासान्निध्ये स पुनरनुगान् भवद्भक्तेस्तत्त्वं पिता शृण्वन् बालप्रकरमखिलं तुस्तुतिपरं वृशान्तप्राहीणं कस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगति अरे क्वासौ क्वासौ सकलजगदात्मा हरिदि प्रभिन्दे स्मस्तम्भं चलितरवाणो दितिसुत अदः पश्चाद्युष्णो न हि वति सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय मा हरे क्वासौ क्वासौ सकलजगदात्मा हरि प्रभिन्दे स्मस्तम्भं चलितकरवाणो दिदिसुतः अधः पश्चाद्युष्णो न हि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय हरे गुरुवायुरप्पा शरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा,